श्री गुरुभ्यो नमः हरिः ॐ। श्रीमद्भागवतम् कैंटो 10 द समम बोनम चैप्टर 59 द किलिंग ऑफ द डेमन नरक। श्रीराजोवाच यता हतो भगवता बौमो येन चता स्त्रियः निरुद्धा एतदा चक्ष्व विक्रमं शार्ङ्गतन्वनः। श्रीशुक उवाच इन्द्रेण हृतचत्रेण हृतकुण्डलबन्धुना हृतामराद्रिस्थानेन ज्ञापितो बहुमचेष्टितम् सपार्यो गरुडारूढः प्राग्ज्योतिषपुरं ययौ गिरिदुर्गै शस्त्रदुर्गैर्जलाज्ञनिलदुर्गमम् मुरपाशायुतैर्घोरैर्दृढै सर्वत आवृतम् गदया निर्बिभेदाद्रीन् शस्त्रदुर्गाणि सायकैः चक्रेणाग्निं जलं वायुं मुरपाशांस्ततासिना शङ्कनादेन यन्त्राणि हृदयानि मनस्विनां प्राकारं गदया गुर्व्या निर्बिभेदगदादरः पाञ्चजन्यध्वनिं श्रुत्वा युगान्ताशनिभीषणं मुरशयान उत्तस्थौ धैर्यपञ्चशिराजलात् त्रिशूलमुद्यम्य सुधुर्निरीक्षणो युगान्तसूर्यानलरोचिरुल्बणः ग्रसं स्त्रीलोकीम् इव पञ्चभिर्मुखैरभ्यद्रवत्तार्क्ष्यसुतं यतोरगः आविद्यशूलं तरसा घरुत्मते निरस्य वक्त्रैर्व्यनदत् स पञ्चभिः सरोदसी सर्वदिशोऽम्बरं महान् आपूरयन् अण्डकटाहमवृणोत् तदा पतद्वैत्रिषिकं घरुत्मते हरिशराभ्याम् अभिनत्रिदोजसा मुखे श्रुतं चापि शरैरताडयत् तस्मै गदां सोऽपि रुषाव्यमुञ्चत तमापतन्तीं गदया गदामृदे गदाग्रजो निर्बिभिदे सहस्रदा उद्यम्य बाहून् अभिदावतोजितः शिरांसि चक्रेण जहारलीलया व्यसुपपाताम्बसि कृत्तशीर्षो निकृत्तशृङ्गोद्रिरिवेन्द्रतेजसा तस्यात्मजा सप्त पितुर्वदातुराः प्रतिक्रियामर्षजुषः समुद्यताः ताम्रोऽन्तरिक्षश्रवणो विभावसुर्वसुर्नपस्मान् अरुणश्च सप्तमः पीठं पुरस्कृत्य चमूपतिमृदे भौमप्रयुक्ता निरघन्द्रुतायुधाः प्रायुञ्जता साध्य शरान् असीन् गदाः शक्तिरुष्टिशूलान् यजिते ऋषोल्बणाः तच्चस्त्रकूटं भगवान् स्वमार्गणैर्
अमोघवीर्यस्तिलषश्चकर्तः तान् पीठमुख्यान् अनयद्यमक्षयम् निकृत्तशीर्षोरुभुजान् ग्रीवर्मणः स्वानीकपान् अच्युतचक्रसायकैः तथा निरस्तान् नरघोधरासुतः निरीक्ष्य दुर्मर्षण आश्रवन्मदैर्गजैपयोधि प्रभवैर्निराक्रमात् दृष्ट्वा सवार्यं गरुडोपरिस्थितम् सूर्योपरिष्टात् सदडिद्घनं यता कृष्णं स तस्मै व्यसृजच्च तग्नीम् योदाश्च सर्वे युगपच्च बिव्यदुः तद्भौमसैन्यं भगवान् गदाग्रजो विचित्रवाजैर्निशितैशिलीमुखैः निकृत्तबाहूरुषिरोद्रविग्रहम् चकारतह्येव हताश्वकुञ्जरम् यानि योदै प्रयुक्तानि शस्त्रास्त्राणि कुरुत्वः हरिस्तान् यच्चिनत्तीक्ष्णैः शरैर्येकैकशस्त्रिभिः उह्यमानः सुपर्णेन पक्षाभ्यां निघ्नता गजान् घुरुत्मता हन्यमानास् तुण्डपक्षनकेर्गजाः पुरं येवाविशन् आर्ता नरको युद्ययुद्यत दृष्ट्वा विद्रावितं सैन्यं गरुडेनार्दितं स्वकं तं भौमप्राहरचक्या वज्रप्रतिहतो यतः नाकंपततया विद्धो मालाहत इव द्विपः शूलं भौमोच्युतं हन्तुम् आददे विततोद्यमः तद्विसर्गात् पूर्वमेव नरकस्य शिरो हरिः अपाहरद्गजस्तस्य चक्रेण क्षुरनेमिना सकुण्डलं चारु किरीटभूषणं बभौ पृथिव्यां पतितं समुज्ज्वलम् हा हेति साद्वितिरुषयः सुरेश्वरा माल्यैर्मुकुन्दं विकिरन्त ईडिरे ततश्च भूकृष्णमुपेत्य कुण्डले प्रतप्तजाम्बूनदरत्नबास्वरे स वै जयन्त्यावनमालयार्पयत् प्राचेतसं चत्रमतो महामणिम् अस्तौषीत् अत विश्वेशं देवी देववरार्चितं प्राञ्जलिप्रणता राजन् भक्तिप्रवणयादिया भूमिर्उवाच नमस्ते देवदेवेश शङ्खचक्रगदादर भक्तेच्छोपात्तरूपाय परमात्मन्नमोऽस्तु ते नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये नमो भगवते तुभ्यं वासुदेवाय विष्णवे पुरुषायादिबीजाय पूर्णबोधाय ते नमः अजायज्जनयित्रेस्य ब्रह्मणेऽनन्तशक्तये परावरात्मन् भूतात्मन् परमात्मन् नमोऽस्तु ते त्वं वै श्रीसृक्षुर्अज उत्कटं प्रभो
तमो निरोदाय बिबर्ष्य संवृतः स्थानाय सत्वं जगतो जगत्पते खाल प्रदानं पुरुषो भवान् परः अहं पयो ज्योतिरता निलो नभो मात्राणि देवा मन इंद्रियाणि कर्ता महान्यत्यकिलं चराचरं त्वय्यद्वितीये भगवन् अयं ब्रह्मः तस्यात्मजोऽयं तव पादपङ्कजं भीतप्रपन्नार्तिहरोपसादितः तत्पालयैनं कुरु हस्तपङ्कजम् शिरस्य मुष्या किल कल्मषापहम् श्रीशुक उवाच इति भूम्यर्तितो वाग्भिर्भगवान् भक्तिनम्रया दत्त्वा वयं भौम गृहं प्राविशत् सकलर्तिमते तत्र राजन्यकन्यानां षट्सहस्राधिकायुतं भौमाहृतानां विक्रम्य राजव्यो ददृशे हरिः तं प्रविष्टं स्त्रियो वीक्ष्य नरवर्यं विमोहिताः मनसा बभ्रिरे भीष्टं पतिं दैवोपसादितम् भूयात्पतिरयं मह्यं धाता तदनुमोदताम् इति सर्वापृतकृष्णे भावेन हृदयं दधुः ताप्राहिणोद्वारवतीं सुमृष्टविरजोऽम्बराः नरया नैर्महाकोशान् रताश्वान् द्रविणं महत् ऐरावतकुले वांश्च चतुर्दन्तां स्तरस्विनः पाण्डुरांश्च चतुष्षष्टिं प्रेरयाम् आस केशवः खत्वा सुरेन्द्रभवनं दत्त्वादित्यै च कुण्डले भोजितस्त्रिदशेन्द्रेण महेन्द्र्याण्या च सप्रियः चोदितो भार्ययोत्पाट्य पारिजातं करुत्मती आरोप्य सेन्द्रान् विबुधान् निर्जित्योपानयत् पुरम् स्थापितः सत्यवामाया गृहोद्यानोपशोभनः अन्वगुर्भ्रमरा स्वर्गात् तद्गन्धा सबलं पटाः यया च आनम्य किरीटकोटिभिः पादौ स्पृशन्नच्युतमर्थसाधनम् सिद्धार्थयेतेन विगृह्यते महान् अहोसुराणां च तमोदिगाढ्यताम् अतो मुहूर्त एकस्मिन् नानागारेषु ता स्त्रियः यतोपयेमे भगवान् तावद्रूपधरोऽव्ययः गृहेषु तासाम् अनपाय तर्कगृहून् निरस्तसां याति स एष्वस्थितः रेमे रमाभिर्निजकामसंप्लुतो यतेतरो गार्हकमेदिकांश्चरन् इत्थं रमापतिमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि न विदुःपदवीं यदीयाम् भेजुर्मुदा विरतमेदि तयानुराग हासावलोकनवसङ्गमजल्पलज्जाः प्रत्युद्गमासनवरर्हणपादशौच
ताम्बूल विश्रमण बीज नगंधमाल्यैः खेश प्रसार शयन स्नपनोपहार्यैः धासीशता अपि विभोर्पित दुस्मदास्यम्। हरिः ॐ तत्सत्।